ो श्री दुर्गाशब्दश्लोकी ॐ अष्ट श्री दुर्गाशब्दश्लोकी सोस्त्रमहामन्त्रस्य नारायणो ऋषिः अनुष्टुपादीनि चन्तांसि श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्रीजगतां प्रीत्यर्थे पाडे विनियोगः ओम्यानि नामभिचेतांसि देवी भगवती हि सा पलाताकृष्य मोहाय माहामाय प्रयच्छति दुर्गे स्मृता हरसि बीदिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुपां ततसि दारित्रदुर्गभयहारिणि कात्वदन्या सर्वोपकारकरणाय शदार्थचित्ता शर्वमङ्गलमाङ्गल्ये शिवे शर्वार्थजातिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते शरणाकदीनार्तपरित्राणापरायणे शर्वस्यार्ति हरे देवी नारायण सर्वशक्तिशमन्विते समन्विते देवी दुर्गा देवी नमोऽस्तु ते रुकान शेषानपहंसि दुष्टा रुष्टा दु कामान् सकलानभीष्टान् त्वामाश्रितानां न पि पन्नराणां स्वामाश्रिताश्रयतां प्रयान्ति பிரசமனம் त्रैलोक्यश किलेश्वरी एवमेवत्वया कार्यம் அஷ்மத்மைனினாசனம் இந்த தினமும் पारायणம் பக்திவன் படிப்பவர்கள் துன்பம் விரோதம் நீங்க பெற்று வீடு நிலம் செல்வம் முதலிய எல்லா நலன்களையும் ஸ்ரீ துர்கையின் அருள்ால் அடைவார்கள்